शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। ॐ शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। ॐ शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। ॐ शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। शतं जीव शरदो वर्धमानः हेमन्तान् शतं वसन्तान् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। ॐ शतं जीव शरदो वर्धमानः शतहेमन्तात् शतं वसन्तात् शतमिन्द्राग्निसविता बृहस्पति शतायुष्मान् भविष्येवं पुनर्भुः। ॐ शान्ति।